सभायाः परमाध्यक्षाः परमवन्दनीय श्री स्वामी चरणाः निरवच्छिन्न शास्त्रां बोध्यालोडन लब्धप्रकाण्ड वैदुष्याः प्रणम्याः आचार्य श्री चरणाः सर्वान् प्रणिपत्य अहम् अद्य मीमांसादर्शने अङ्गत्वनिर्णायकानि षट् प्रमाणानि निरूपयितुम् ईहे। अर्थसंग्रहकारेण विधेः चातुर्विध्यं प्रतिपादितम्। उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः चेति। तत्र अङ्गप्रधानसम्बन्धबोधकविधिः विनियोगविधिः। अंगस्य प्रधानेन सह अंगांगी भावलक्षणो यः सम्बन्धस् तस्य बोधक इत्यर्थः। तत्र यः परार्थः भवति शेषः भवति स एव अंगत्वेन अंगीक्रियते। यच्च प्रधानं तदेव अंगीशेषी इति वा उच्यते। यथा दधना जुहोति इति। अत्र दधना इति तृतीया श्रुत्या दधनम् अंगत्वं ज्ञायते। यत्र तृतीया श्रुतिस् तत्र तत्सामानाधिकरण्येन अंगत्वम् अंगीक्रियते। द्वितीया श्रुतिस्तु यदुत्तरं श्रूयते तन्निष्ठोद्देश्यत्व समानाधिकरण प्राधान्यं बोधयन्ति तद्भिन्ननिष्ठम् अंगत्वं ग्राहयति इति विशेषः। तथा च दधिनिष्ठाङ्गता निरूपिताङ्गितावान् होमः इति भवति। एतादृशाङ्गत्वपरिचायकानि च प्रमाणानि षट् भवन्ति। श्रुतिः, लिङ्गं, वाक्यं, प्रकरणं, स्थानं, समाख्या चेति। तथा च सूत्रं श्रुति, लिंग, वाक्य, प्रकरण, स्थान, समाख्यानां समवाये पारदौर्बल्यम् अर्थविप्रकर्षात् इति। मंत्र, देवता, हविरादि द्रव्याणां विनियोगः कुत्र कर्तव्यः इति इमाम् आकांक्षां निर्धारयन्ति श्रुत्यादि षट् प्रमाणानि प्रवर्तन्ते। यदि इमानि षट् प्रमाणानि एकस्मिन् काले अथवा सर्वदा एकत्र प्रावर्तिष्यन्त तर्हि अनवस्था स्यात्। अतः पारदौर्बल्यम् अर्थविप्रकर्षात् इत्युक्तम्। यत्र प्रमाणद्वयस्य सन्निपातः तत्र पूर्वापेक्षया अपरं प्रमाणं दुर्बलम् इत्युच्यते। अर्थात् श्रुतेः सर्वापेक्षया प्राबल्यं, ततः दौर्बल्यं लिङ्गस्य, ततो दौर्बल्यं वाक्यस्य इत्यादि। एवञ्च एतत् क्रमानुसारं सर्वेषां प्रमाणानां निर्णायकत्वेन मुख्यत्वेन च श्रुतिः एव अन्तिमत्वेन तिष्ठति। अस्याः अपेक्षया अन्ये लिङ्गादयः सर्वे दुर्बलाः भविष्यन्ति। अत्र च हेतुः अर्थविप्रकर्षः, अर्थात् विनियोगरूपो योऽर्थस्तेन सह विप्रकर्ष इति। विप्रकर्ष इत्युक्ते विलम्बेनोपस्थितिः। अर्थात् श्रुतिः साक्षात् विनियोगं प्रकल्पयति। लिङ्गं श्रुतिकल्पनाद्वारेण कल्पितश्रुत्या विनियोगं प्रवर्तयति। वाक्यञ्च लिङ्गश्रुत्योः उभयोः कल्पनाद्वारा कल्पितश्रुतिद्वारेण प्रवर्तकम्। प्रकरणं पुनः वाक्यलिङ्गश्रुतीनां कल्पकम्। एवं स्थानसमाख्येऽपि प्रकरणादिकल्पनापूर्वक कल्पितश्रुतिद्वारैव प्रवर्तिके इति पूर्वापेक्षया विनियोगरूपार्थेन विप्रकर्षात् पूर्वापेक्षया परेषां दौर्बल्यम् इति भावः। तत्र निरपेक्षो रवः श्रुतिः। लिङ्गादि प्रमाणान्तरनिरपेक्षत्वे सति अङ्गबोधकशब्दत्वं श्रुतिरित्यर्थः। सा च विधात्री, अभिधात्री, विनियोक्तृभेदेन त्रिधा। पुनः प्रकारान्तरेण सा श्रुतिः द्विप्रकारात्मिका भवति। एका साक्षात् पठिता, अन्या अनुमिता। प्रथमस्य उदाहरणम् ऐन्द्रियागार्हपत्यमुपतिष्ठते इति। अत्र हि कदाचन स्तरीरसि नेन्द्रससिदा सुखे उपपेन्नु भगवन् भूय इन्नुते दानं देवस्य पृच्छ्यते इत्यस्य ऋचः गार्हपत्याग्न्युपस्थाने विनियोगः क्रियते। तथा हि इयं ऋक् ऐन्द्रियऋक् इत्युच्यते। ऐन्द्रियागार्हपत्यमुपतिष्ठते इति विधायकं ब्राह्मणवाक्यम्। अत्र ऐन्द्रिया इत्यत्र ऐन्द्रियपदोत्तरतृतीया श्रुत्या तत्समानाधिकरणाङ्गनिरूपिताङ्गित्वं यागे बुध्यते। एवञ्च अत्र साक्षात् श्रुत्या विनियोगः। श्रुतिभिन्नलिङ्गादिप्रमाणस्थले तु कल्पिता श्रुतिः भवति। एवं वाक्यतो कल्पितं लिङ्गं कुत्रचित् च साक्षात् इति लिङ्गादीनाम् अपि द्वैविध्यं ज्ञेयम्। एवञ्च सामर्थ्यं सर्वशब्दानां लिङ्गम् इत्यभिधीयते इति वितद्धौरेयकुमारीलभट्टवचनात् शब्दसामर्थ्यं लिङ्गम्। यथा श्योनं ते सदनं कृणोमि कृतस्य धारया सुषेवं कल्पयामि तस्मिन् सीतामृतप्रतिदिशव्रीहीणां मेधसु मनस्यमानः दर्शपूर्णमाशोरयं मन्त्रः प्रयुज्यते। तत्र यवप्रकृतिकः व्रीहिप्रकृतिको वा पुरोडाशः द्रव्यम्। अत्र मन्त्रे पूर्वार्धे सदनं कृणोमि इति सदनकरणरूपार्थप्रकाशनसामर्थ्यात् उत्तरार्धस्य साधनकरणे विनियोगः। अत्र सदनकरणं नाम पात्र्यां घृतलेपनम्। साधनं नाम तत्र पुरोडाशस्थापनमिति। अत्र च मन्त्रात् पूर्वमर्थप्रकाशनम्।
ततः लिङ्गरूपसामर्थ्यकल्पना सदनग्रहण सदनान्तरं साधनग्रहणस्य अर्थात् अत्र च मन्त्रात् पूर्वम् अर्थप्रकाशनं ततः लिङ्गरूपसामर्थ्यकल्पना ततः पूर्वार्धेन सदनकरणं कुर्यात् उत्तरार्धेन साधनं कुर्यात् इति कल्पितश्रुतिभ्यां पूर्वार्धस्य सदनकरणे पूर्णासस्थापनम् कल्पितश्रुतिभ्यां पूर्वार्धस्य सदनकरणे उत्तरार्धस्य च साधनकरणे विनियोगः समभिव्याहारो वाक्यं यथा यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इत्यत्र पर्णता जुह्वोः समभिव्याहारात् पर्णतायाः जुह्वङ्गत्वं पलाशनिर्मितो यज्ञपात्रविशेषः जुहुः श्योनं ते सदनं कृणोमि इत्यादावपि तस्मिन् सीतामृत इत्यनेन अर्थैक्यप्रतिपादनात् अर्थिकत्वात् एकं वाक्यम् इति सिद्धान्तात् एकवाक्यत्वेन पूर्वोत्तरार्धयोः उभयोः अपि वाक्यरूपप्रमाणेन सदनकरणाङ्गत्वे साधनकरणाङ्गत्वे वा प्राप्ते वाक्यात् लिङ्गस्य प्रबलत्वेन लिङ्गप्रमाणेन एव पूर्वार्धस्य सदनकरणाङ्गत्वम् उत्तरार्धस्य च साधनकरणाङ्गत्वं निश्चीयते इति उभयाकाङ्क्षा प्रकरणं यथा दर्शपूर्णमासाभ्यां यजेत स्वर्गकामः इत्यत्र दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् इति वाक्यार्थे निष्पन्ने उपकारका निर्देशात् दर्शपूर्णमासाभ्यां कथं स्वर्गं भावयेत् इति कथं भावाकाङ्क्षा इति कर्तव्याकाङ्क्षा उदेति इयमेव उपकारकाकाङ्क्षा उच्यते उपकारकाकाङ्क्षा एवमेव समिधो यजति इत्यत्र समिध यागेन भावयेत् इति वाक्यार्थबोधे निष्पन्ने फलविशेषस्य निर्देशात् किं भावयेत् इत्युपकार्याकाङ्क्षा इत्थञ्च परस्परम् उपकार्योपकारकाङ्क्षायाः सत्त्वेन प्रकरणरूपप्रमाणात् समिधो यजतीत्यादि प्रयाजानां दर्शपूर्णमासनिरूपिताङ्गत्वं निश्चीयत इति अत्रापि प्रकरणात् वाक्यकल्पना लिङ्गकल्पनापूर्वक कल्पितश्रुत्यैव विनियोगो बुद्ध्यः इदं च प्रकरणं क्रियाया एव विनियोजकं भवति कथं भावाकाङ्क्षाया क्रियया एव उपशमात् देशसामान्यं स्थानं तच्च द्वैविधं पाठसादेश्यम् अनुष्ठानसादेश्यं च तत्र पाठसादेश्ये यथासङ्ख्य पठितमन्त्राणां यथासङ्ख्यं विनियोगः अनुष्ठानसादेश्ये च व्युत्क्रमाणाम् अपि मन्त्राणाम् अनुष्ठानसादेश्यं सादेश्यं तत्र अनुष्ठानसादेश्ये यथासङ्ख्य पठितमन्त्राणां यथासङ्ख्यं विनियोगः अनुष्ठानसादेश्ये च व्युत्क्रमाणाम् अपि मन्त्राणाम् अनुष्ठानक्रमानुरोधेन विनियोगः समाख्या च यौगिकः शब्दः यत्र समाख्या च यौगिकः शब्दः यत्र अन्यप्रमाणा प्रसक्तिस्तत्रैव समाख्याद्वारा अङ्गत्वनिर्णयः क्रियते अस्याश्च समाख्यायाः सर्वापेक्षया दौर्बल्यम् अ इति अष्टाध्यायीस्थसूत्रवत् तत्र च हेतुः अर्थविप्रकर्षः समाख्या हि प्रथमं स्वार्थम् अभिधत्ते ततस्तत्र समाख्याद्वारा अर्थो निर्णयः तत्र पुनः क्रमशः स्थानं प्रकरणं वाक्यं लिङ्गं श्रुतिश्च कल्पनीया इति एतेषां बलाबलत्वम् अपि यथायथम् ऊहनीयम् अद्य समयाभावात् अधुनैव विरमामि धन्यवादः